सर्वागभिन्नं किमपि यदवभातं तद्धि रूपं तवैव मूर्तित्रयेश्वर सदाशिव पञ्चकं यत् प्राहः परात्मवपुरेव सदाशिवोऽस्मिन् तत्रेश्वरस्तु स विकुण्ठपदस्त्वमेव त्रित्वं पुनर्भजसि सत्यपदे त्रिभागे तत्रापि सात्विकतनुं तव विष्णुमाहुः धाता तु सत्त्वविरलो रजसैव पूर्णः सत्त्वोत्कटत्वमपि चास्ति तमो विकार चेष्टादिकञ्च तव शङ्करनाम्नि मूर्तौ तञ्च त्रिमूर्त्यतिगतं परपूरुषं त्वां सर्वात्मनापि खलु सर्वमयत्वहेतोः शंसन्त्युपासनविधौ तदपि स्वतस्तु त्वद्रूपमित्यतिदृढं बहुनः प्रमाणम् श्रीशङ्करोऽपि भगवान् सकलेषु तावत् त्वामेव मानयति यो न हि पक्षपाती त्वन्निष्टमेव सहि नाम सहस्रकादि व्याख्याद्भवत्स्तुतिपरश्च गतोऽन्ते मूर्तित्रयातिगमुवाच च मन्त्रशास्त्रस्य आदौ कलाय सुषमं सकलेश्वरं त्वां ध्यानं च निष्कलमसौ प्रणवे खलूक्त्वा त्वामेव तत्र सकलं निजगादनान्यम् समस्तसारे च पुराणसङ्ग्रहे विसंशयं त्वन्महिमैव वर्ण्यते त्रिमूर्तियुक्सत्यपदत्रिभागतः परं पदं ते कथितं न शूलिनः यद्ब्राह्म्यकल्प इह भागवतद्वितीय स्कन्धोदितं वपुरणावृतमीशधात्रे तस्यैव नाम हरिशर्वमुखं जगाद श्रीमाधवः शिवपरोऽपि पुराणसारे ये स्वप्रकृत्यनुगुणा गिरीशं भजन्ते तेषां फलं हि दृढयैव तदीयभक्त्या व्यासो हि तेन कृत्वान् अधिकारी हेतोः स्कान्दादिकेषु तव हानिवचोऽर्थवादैः